आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। ॐ नारायणाय विद्महे पवनकुमार धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। ॐ श्रीकृष्ण परमात्मने नमः। श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः। पुरुषोत्तमप्राप्तियोगः। श्रीभगवानुवाच भूतमूलमदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदविदुः। अधश्च योग्यं प्रसुता तस्य शाखाः गुणप्रवृत्ता विषयप्रवालाः। अधश्च मूल्याननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्मेह तदोपलभ्यते नातो न चादिं न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गसस्येन दृढेन चित्वा ततः पदं तत्परिमार्जितव्यम् यस्मिन् गता न विवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति सुरां पुराणे। निर्माणमोहार्जितसङ्गदोषाः आध्यात्मनित्या विनिरुद्धकामाः वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्तः मूढा पदमव्ययन्ततो न तद्भासते सूर्यः न शशाङ्को न पावकः यद्गत्वा निवर्तन्ते तत्पापदमम्। ॐ तत्सत्। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमप्राप्तियोगो नाम पञ्चदशोऽध्यायः। ॐ शान्ति शान्ति शान्तिः। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्ति शान्ति शान्तिः। ॐ सहना भवतु सहनौ भुनक्तु सह